श्री गणेशाय नमः। अथ श्री पुरुषोत्तम स्तोत्र। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री विष्णु शतनाम स्तोत्र। ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसन्दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। अथ श्री गोविन्द शरणागति स्तोत्र। गोविन्द गोकुलपते वसुदेवसूनो गोपालकृष्ण गरुडध्वज गोपीनाथ श्रीवासुदेव पुरुषोत्तम पद्मनाभ त्रायस्व केशव हरे शरणागतं मां ब्रह्मण्यदेव जनवल्लभ दीनबन्धो लक्ष्मीनिवास करुणालय कंस शत्रो
वैकुंठनाथ धरणीधर धर्मरूप त्रायस्व केशव हरे शरणागतं मां लक्ष्मीपते कमललोचन कल्मषारे वाराह वामन जनार्दन नन्दसूनो पीताम्बरच्युत हरे मधुकैटभारे त्रायस्व केशव हरे शरणागतं मां श्रीरामचन्द्र रघुनाथ जगच्छरण्य राजीवलोचन धनुर्धर रावणारे सीतापते रघुपते रघुवीर राम त्रायस्व केशव हरे शरणागतं मां नारायणाभ्यय विभो भवबन्धनाश वेदांत विद्य यदुनन्दन विश्वरूप श्रीवत्स श्रीधर गदाधर शङ्खपाणे त्रायस्व केशव हरे शरणागतं मां गोपीपते यदुपते नवनीत चौर वृन्दावनेश मुरलीधर पद्मपाणे गोवर्धनोद्धरणधीर मुकुन्द शौरे त्रायस्व केशव हरे शरणागतं मां सर्वज्ञ सर्वद शरण्य कृपा समुद्र कारुण्यरूप कमलाकर कैटभारे दारिद्र्य दुःख विनिवारण विश्वबन्धो त्रायस्व केशव हरे शरणागतं मां हे राधिका प्रिय अनंत मुकुंद कृष्ण विश्वेश्वराखिल गुरो कमलायताक्ष नारायणादि पुरुषेश पुराण विष्णु त्रायस्व केशव हरे शरणागतं मां हे ईड्य यादवपते सरसीरुहाक्ष चैतन्य रूप परमेश्वर पूर्णकाम अध्यात्मदीप परमेश पुराण जिष्णु त्रायस्व केशव हरे शरणागतं मां पद्मापते मधुरिपो जगदेक साक्षिन् भृत्यार्तिनाशन नरेश्वर देव देव चाणूरमर्दन चतुर्भुज चक्रपाणि त्रायस्व केशव हरे शरणागतं मां भोराधिका हृदय जीवन सुंदरांग ब्रह्मादिदेव परिपालक दैत्य शत्रु केशि प्रलंब बकधेनुक प्राणहारिन् त्रायस्व केशव हरे शरणागतं मां श्रीकृष्ण शरण स्तोत्रम तदीय गुण संयुतं सर्वाशुभहरं दिव्यं पठनात् भक्तिदनृणाम् अथ श्रीमद्भगवद्गीता पंचदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि
भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री चतुश्लोकी भागवतम्। अहमेवासमेवाग्रे नान्यद् यत् सत्परं पश्चादहं यदि तच्च यो वशिष्येत सोऽस्म्यहं ऋतीर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यात् आत्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। श्रीनारायणार्पणमस्तु। अथ श्री पुरुषोत्तम स्तोत्रम्। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री विष्णु शतनाम स्तोत्रम्।
ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुं आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। अथ श्री गोविंद शरणागति स्तोत्रम्। गोविंद गोकुलपते वसुदेवसूनो गोपालकृष्ण गरुडध्वज गोपीनाथ श्रीवासुदेव पुरुषोत्तम पद्मनाभ त्रायस्व केशव हरे शरणागतं मां ब्रह्मण्यदेव जनवल्लभ दीनबन्धो लक्ष्मीनिवास करुणालय कंसशत्रो वैकुण्ठनाथ धरणीधर धर्मरूप त्रायस्व केशव हरे शरणागतं मां लक्ष्मीपते कमललोचन कल्मषारे वाराह वामन जनार्दन नन्दसूनो पीताम्बरच्युत हरे मधुकैटभारे त्रायस्व केशव हरे शरणागतं मां श्रीरामचन्द्र रघुनाथ जगच्छरण्य राजीवलोचन धनुर्धर रावणारे सीतापते रघुपते रघुवीर राम त्रायस्व केशव हरे शरणागतं मां नारायणाभ्यय विभो भवबन्धनाश वेदांत विद्य यदुनन्दन विश्वरूप श्रीवत्स श्रीधर गदाधर शङ्खपाणे त्रायस्व केशव हरे शरणागतं मां गोपीपते यदुपते नवनीत चौर वृन्दावनेश मुरलीधर पद्मपाणे गोवर्धनोद्धरणधीर मुकुन्द शौरे त्रायस्व केशव हरे शरणागतं मां सर्वज्ञ सर्वद शरण्य कृपा समुद्र कारुण्यरूप कमलाकर कैटभारे दारिद्र्य दुःख विनिवारण विश्वबन्धो त्रायस्व केशव हरे शरणागतं मां हे राधिका प्रिय अनंत मुकुंद कृष्ण विश्वेश्वराखिल गुरो कमलायताक्ष नारायणादि पुरुषेश पुराण विष्णु त्रायस्व केशव हरे शरणागतं मां हे ईड्य यादवपते सरसीरुहाक्ष चैतन्य रूप परमेश्वर पूर्णकाम
अध्यात्मदीप परमेश पुराण जिष्णो त्रायस्व केशव हरे शरणागतं मां पद्मापते मधुरिपो जगदेक साक्षिन् भृत्यार्तिनाशन नरेश्वर देव देव चाणूरमर्दन चतुर्भुज चक्रपाणि त्रायस्व केशव हरे शरणागतं मां भोराधिका हृदय जीवन सुंदरांगो ब्रह्मादिदेव परिपालक दैत्य शत्रु केशि प्रलंब बकधेनुक प्राणहारिन् त्रायस्व केशव हरे शरणागतं मां श्रीकृष्ण शरण स्तोत्रम तदीय गुण संयुतम सर्वाशुभहरं दिव्यं पठनात् भक्तिदनृणाम्। अथ श्रीमद्भगवद्गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री चतुश्लोकी भागवत। अहमेवासमेवाग्रे नान्यद् यत् सत्परं पश्चादहं यदि तच्च यो वशिष्येत सोऽस्म्यहं ऋतीर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यात् आत्मनो मायां
यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। श्रीनारायणार्पणमस्तु। अथ श्री पुरुषोत्तम स्तोत्र। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री विष्णु शतनाम स्तोत्र। ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। अथ श्री गोविन्द शरणागति स्तोत्र।
गोविंद गोकुलपते वसुदेव सूनो गोपाल कृष्ण गरुड़ध्वज गोपीनाथ श्रीवासुदेव पुरुषोत्तम पद्मनाभ त्रायस्व केशव हरे शरणागतं मां ब्रह्मण्यदेव जनवल्लभ दीनबन्धो लक्ष्मीनिवास करुणालय कंस शत्रु वैकुंठनाथ धरणीधर धर्मरूप त्रायस्व केशव हरे शरणागतं मां लक्ष्मीपते कमललोचन कल्मषारे वाराह वामन जनार्दन नन्दसूनो पीताम्बरच्युत हरे मधुकैटभारे त्रायस्व केशव हरे शरणागतं मां श्रीरामचन्द्र रघुनाथ जगच्छरण्य राजीवलोचन धनुर्धर रावणारे सीतापते रघुपते रघुवीर राम त्रायस्व केशव हरे शरणागतं मां नारायणाभ्यय विभो भवबन्धनाश वेदांत विद्य यदुनंदन विश्वरूप श्रीवत्स श्रीधर गदाधर शंखपाणे त्रायस्व केशव हरे शरणागतं मां गोपीपते यदुपते नवनीत चौर वृंदावनेश मुरलीधर पद्मपाणे गोवर्धनोद्धरण धीर मुकुंद शौरे त्रायस्व केशव हरे शरणागतं मां सर्वज्ञ सर्वद शरण्य कृपा समुद्र कारुण्य रूप कमलाकर कैटभारे दारिद्र्य दुःख विनिवारण विश्वबन्धो त्रायस्व केशव हरे शरणागतं मां हे राधिका प्रिय अनंत मुकुंद कृष्ण विश्वेश्वराखिल गुरो कमलायताक्ष नारायणादि पुरुषेश पुराण विष्णु त्रायस्व केशव हरे शरणागतं मां हे ईड्य यादवपते सरसीरुहाक्ष चैतन्य रूप परमेश्वर पूर्ण काम अध्यात्मदीप परमेश पुराण जिष्णु त्रायस्व केशव हरे शरणागतं मां पद्मापते मधुरिपो जगदेक साक्षिन् भृत्यार्तिनाशन नरेश्वर देव देव चाणूरमर्दन चतुर्भुज चक्रपाणि त्रायस्व केशव हरे शरणागतं मां भोराधिका हृदय जीवन सुंदरांग ब्रह्मादिदेव परिपालक दैत्य शत्रु केशि प्रलंब बकधेनुक प्राणहारिन् त्रायस्व केशव हरे शरणागतं मां श्रीकृष्ण शरण स्तोत्रम तदीय गुण संयुतम सर्वाशुभहरं दिव्यं पठनात् भक्तिदनृणाम् अथ श्रीमद्भगवद्गीता पंचदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं
विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री चतुश्लोकी भागवतम्। अहमेवासमेवाग्रे नान्यद् यत् सत्परं पश्चादहं यदि तच्च यो वशिष्येत सोऽस्म्यहं ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यात् आत्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। श्रीनारायणार्पणमस्तु। अथ श्री पुरुषोत्तम स्तोत्रम्। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री विष्णु शतनाम स्तोत्रम्।
ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। अथ श्री गोविंद शरणागति स्तोत्रम्। गोविंद गोकुलपते वसुदेवसूनो गोपालकृष्ण गरुडध्वज गोपीनाथ श्रीवासुदेव पुरुषोत्तम पद्मनाभ त्रायस्व केशव हरे शरणागतं मां ब्रह्मण्यदेव जनवल्लभ दीनबन्धो लक्ष्मीनिवास करुणालय कंसशत्रो वैकुण्ठनाथ धरणीधर धर्मरूप त्रायस्व केशव हरे शरणागतं मां लक्ष्मीपते कमललोचन कल्मषारे वाराह वामन जनार्दन नन्दसूनो पीताम्बरच्युत हरे मधुकैटभारे त्रायस्व केशव हरे शरणागतं मां श्रीरामचन्द्र रघुनाथ जगच्छरण्य राजीवलोचन धनुर्धर रावणारे सीतापते रघुपते रघुवीर राम त्रायस्व केशव हरे शरणागतं मां नारायणाभ्यय विभो भवबन्धनाश वेदान्तवेद्य यदुनन्दन विश्वरूप श्रीवत्स श्रीधर गदाधर शङ्खपाणे त्रायस्व केशव हरे शरणागतं मां गोपीपते यदुपते नवनीतचौर वृन्दावनेश मुरलीधर पद्मपाणे गोवर्धनोद्धरणधीर मुकुन्द शौरे त्रायस्व केशव हरे शरणागतं मां सर्वज्ञ सर्वद शरण्य कृपा समुद्र कारुण्यरूप कमलाकर कैटभारे दारिद्र्य दुःख विनिवारण विश्वबन्धो त्रायस्व केशव हरे शरणागतं मां हे राधिका प्रिय अनंत मुकुंद कृष्ण विश्वेश्वराखिल गुरो कमलायताक्ष नारायणादि पुरुषेश पुराण विष्णु त्रायस्व केशव हरे शरणागतं मां हे ईड्य यादवपते सरसीरुहाक्ष चैतन्य रूप परमेश्वर पूर्णकाम
अध्यात्मदीप परमेश पुराण जिष्णो त्रायस्व केशव हरे शरणागतं मां पद्मापते मधुरिपो जगदेक साक्षिन् भृत्यार्तिनाशन नरेश्वर देव देव चाणूरमर्दन चतुर्भुज चक्रपाणि त्रायस्व केशव हरे शरणागतं मां भोराधिका हृदय जीवन सुंदरांगो ब्रह्मादिदेव परिपालक दैत्य शत्रु केशि प्रलंब बकधेनुक प्राणहारिन् त्रायस्व केशव हरे शरणागतं मां श्रीकृष्ण शरण स्तोत्रम तदीय गुण संयुतम सर्वाशुभहरं दिव्यं पठनात् भक्तिदनृणाम्। अथ श्रीमद्भगवद्गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री चतुश्लोकी भागवत। अहमेवासमेवाग्रे नान्यद् यत् सत्परं पश्चादहं यदि तच्च यो वशिष्येत सोऽस्म्यहं ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि
तद्विद्यात् आत्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। श्रीनारायणार्पणमस्तु। अथ श्री पुरुषोत्तम स्तोत्रम्। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री विष्णु शतनाम स्तोत्रम्। ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः।
अथ श्री गोविंद शरणागति स्तोत्र। गोविंद गोकुलपते वसुदेव सूनो गोपाल कृष्ण गरुड़ध्वज गोपीनाथ श्रीवासुदेव पुरुषोत्तम पद्मनाभ त्रायस्व केशव हरे शरणागतं मां ब्रह्मण्यदेव जनवल्लभ दीनबन्धो लक्ष्मीनिवास करुणालय कंस शत्रो वैकुंठनाथ धरणीधर धर्मरूप त्रायस्व केशव हरे शरणागतं मां लक्ष्मीपते कमललोचन कल्मषारे वाराह वामन जनार्दन नंदसूनो पीताम्बरच्युत हरे मधुकैटभारे त्रायस्व केशव हरे शरणागतं मां श्रीरामचंद्र रघुनाथ जगच्छरण्य राजीवलोचन धनुर्धर रावणारे सीतापते रघुपते रघुवीर राम त्रायस्व केशव हरे शरणागतं मां नारायणाभ्यय विभो भवबन्धनाश वेदांत विद्य यदुनंदन विश्वरूप श्रीवत्स श्रीधर गदाधर शंखपाणे त्रायस्व केशव हरे शरणागतं मां गोपीपते यदुपते नवनीत चौर वृंदावनेश मुरलीधर पद्मपाणे गोवर्धनोद्धरण धीर मुकुंद शौरे त्रायस्व केशव हरे शरणागतं मां सर्वज्ञ सर्वद शरण्य कृपा समुद्र कारुण्य रूप कमलाकर कैटभारे दारिद्र्य दुःख विनिवारण विश्वबन्धो त्रायस्व केशव हरे शरणागतं मां हे राधिका प्रिय अनंत मुकुंद कृष्ण विश्वेश्वराखिल गुरो कमलायताक्ष नारायणादि पुरुषेश पुराण विष्णु त्रायस्व केशव हरे शरणागतं मां हे ईड्य यादव पते सरसीरुहाक्ष चैतन्य रूप परमेश्वर पूर्ण काम अध्यात्मदीप परमेश पुराण जिष्णु त्रायस्व केशव हरे शरणागतं मां पद्मापते मधुरिपो जगदेक साक्षिन् भृत्यार्तिनाशन नरेश्वर देव देव चाणूरमर्दन चतुर्भुज चक्रपाणि त्रायस्व केशव हरे शरणागतं मां भोराधिका हृदय जीवन सुंदरांग ब्रह्मादिदेव परिपालक दैत्य शत्रु केशि प्रलंब बकधेनुक प्राणहारिन् त्रायस्व केशव हरे शरणागतं मां श्रीकृष्ण शरण स्तोत्रम् तदीय गुण संयुतं सर्वाशुभहरं दिव्यं पठनात् भक्तिदनृणाम्। अथ श्रीमद्भगवद्गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति
यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री चतुश्लोकी भागवतम्। अहमेवासमेवाग्रे नान्यद् यत् सत्परं पश्चादहं यदि तच्च यो वशिष्येत सोऽस्म्यहं ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यात् आत्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। श्रीनारायणार्पणमस्तु।